हरि ओम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीगुरुभ्यो नमः। सर्वेभ्यो नमस्कारः। मम नाम शुभजित् पण्डा। केन्द्रीयसंस्कृतविश्वविद्यालयस्य श्रीराजीवगान्धिपरिसरस्य शिक्षाशास्त्री द्वितीयवर्षस्य छात्रः। अद्य विषयः ह्यूमन् एन्वैरन्मेण्ट् इण्टरेक्शन्। अस्मत् श्रीराजीवगान्धिपरिसरस्य शिक्षाशास्त्रीविद्याशाखापक्षतः गते फर्वरी मासस्य 25तमे दिनाङ्के पर्यावरणशिक्षा इति पत्रस्य अङ्गत्वेन शिक्षाशास्त्री द्वितीयवर्षीयछात्राणां कृते कक्षाप्रकोष्ठात् बहिः अनुभवात्मकशिक्षणप्रदानाय अस्मदाचार्यैः प्रोफेसर् हरिप्रसादवर्यैः काचित् परिकल्पना कृता आसीत्। परिकल्पना का इत्युक्तौ समेऽपि द्वितीयवर्षीयाः परिसरस्य बालकछात्रावासस्य पुरतः विद्यमान आम्रवाटिकां गत्वा आम्रवृक्षैः तथा इतरवृक्षैः सह तादात्म्यसम्बन्धं विशिष्टानुभवं च अवाप्य स्वानुभूत्याधारितलेखनकार्यं विधाय सङ्कल्पं च स्वीकुर्युः इति। द्रष्टुं शक्नुवन्ति भवन्तः, अस्माकं छात्राध्यापकाः छात्राध्यापिकाश्च तत्र आम्रवाटिकां गत्वा स्वस्वकार्ये निमग्नाः। अहमपि तत्र गतवान् आसम्। तत्र मया किम् अनुभूतम् इत्युक्तौ अहं तत्र गत्वा एकस्य आम्रवृक्षस्य उपरि आरूढवान्। सर्वेपि अधोभागे आसन्। केचन उत्पीठिकायाम् उपविष्टाः। सुखेन उपवेशनार्थम् एतस्य नाम पार्श्वे चित्रमपि दृश्यते। एतस्य वृक्षस्य उपरि अहम् आरूढवान् आसम्। आरोहणवेलायां वृक्षः पृष्टवान्, अद्य सर्वे किमर्थमत्र आगताः इति। मया कक्षायाः विषये सर्वं श्रावितम्। तत्र उपवेशनात् परं मध्ये मध्ये मन्दं मन्दं वायुः वाति, शाखानाम् आलोडनं, पत्राणां च कम्पनम्। अहो, कश्चन महान् अनुभवः। तत्र शाखायाम् उपविश्य मया वृक्षेण सह किञ्चित् लघु सम्भाषणं विहितम्। किञ्चित् लेखनकार्यमपि कृतमासीत्। सम्भाषणवेलायां तस्य स्वाभिप्रायं पृष्टवान्। सः अवदत्, पश्यतु, अधोभागे कथं प्लास्टिक् इत्यादि पातितं। गते वर्षे तु शिक्षाशास्त्री विभागच्छात्राः आगत्य सर्वं स्वच्छताकार्यं कृतवन्तः आसन्। पुनः भवननिर्माणकार्ये ये रताः ते एवञ्च अन्ये छात्राः कथं सिमेण्ट् ब्याग् इत्यादि क्षिप्तवन्तः। सः इतोपि अवदत्, तत्र कथम् इष्टिकायाः स्तूपं कृतवन्तः पश्यतु एकवारं। जलमेव अन्तः न गच्छति भोः। यत्र वृक्षाः न सन्ति तत्रापि स्थापयितुं शक्यते खलु। इतोपि यदा फलानि भवन्ति छात्रावासीयाः अपक्वफलम् इष्टिकाक्षेपणं कृत्वा सर्वाणि अपहरन्ति। सर्वं भवन्तः एव स्वीकुर्वन्ति चेत् पक्षिणः किं खादन्ति। मम वंशवृद्धिः वा कथं। भवन्तः नूतनं तु न रोपयन्ति, अपि तु फलानि सर्वाणि नयन्ति वा। पश्यन्तु, चित्रे अपि दृश्यते कथम् इष्टिकायाः स्तूपं पुनश्च सिमेण्ट् ब्याग् इत्यादि क्षिप्तवन्तः। एतावत् श्रुत्वा अहम् उक्तवान्, अस्तु पश्यामः, समस्यायाः समाधानं झटिति करिष्यामः इति। तत्रैव उपविश्य
किञ्चित् लेखनकार्यमपि कृतवान्। तदा एवम् अनुभूतं कक्षाप्रकोष्ठेऽपि एतावत् शीघ्रं विषयाः न स्मर्यन्ते यथा तदा स्मृतं। पुनश्च कक्षायां नायकः नायिका वा भवतु वदति चेदपि कोलाहलं कुर्वन्ति, तेन मनसः चाञ्चल्यं भवति। किन्तु तत्र प्रायः सर्वेपि तस्मिन् समये शान्ताः आसन्। एवञ्च परिसरेऽपि तस्मिन् समये अन्यकक्षासु कक्षाः जायमाना आसीत्। तेन वातावरणं शान्तं स्निग्धं च आसीत्। अतीव आनन्दम् अनुभूतम्। एवञ्च प्रथमः कालांशः आसीत् इत्यतः मनसि अपि चञ्चलता नासीत्। बहु उत्तमम् आसीत्। विचारः, चिन्तनं, मम चिन्तनम्। मम चिन्तनं किमित्युक्तौ अहं वृक्षस्य माहात्म्यं चिन्तितवान्। सुभाषिते अपि उच्यते, सुवर्णं रजतं वज्रं न किञ्चिदुपकारकं, प्राणं ददाति लोकेऽस्मिन् वायुनीरान्न सूक्तयः इति। सुवर्णं नाम गोल्ड्, रजतं नाम सिल्वर्, वज्रं नाम डैमण्ड्स्, न किञ्चित् उपकारकं, किञ्चिदपि न उपकारकम्, उपकाराय न कल्पते इति। प्राणं ददाति, अस्माकं कृते प्राणं ददाति लोकेऽस्मिन्, अस्मिन् लोके के वायु नीर अन्नं सूक्तयः। वायुः नाम एर्, नीर जलम्, अन्नं फुड्, सूक्तयः गुड् वर्ड्स्। अतः वायु पुनश्च जलं पुनश्च अन्नम् आवश्यकं चेत् अस्माभिः किं कर्तव्यम् इत्युक्तौ वृक्षस्य संरक्षणं कर्तव्यं, परिवेशस्य संरक्षणं कर्तव्यं। परिवेशस्य हानिं वयं जनयामश्चेत् वयम् इतः परं सम्यक्तया जीवितुं न शक्नुमः इत्येव। अनन्तरं द्वितीयं श्लोकं पश्यामः। छायामन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे, फलान्यपि परार्थाय वृक्षाः सत्पुरुषाः इव। नाम वृक्षाः सत्पुरुषाः, वृक्षाः सुपुरुषाः। किमर्थं? छायाम् अन्यस्य कुर्वन्ति, अन्यस्य कृते छायां प्रयच्छति। वृक्षाः छायां प्रयच्छन्ति अन्यस्य कृते। स्वयम् आतपे, स्वयं रौद्रे तिष्ठति। वृक्षाः स्वयं रौद्रे तिष्ठन्ति, परन्तु अन्यस्य कृते छायां यच्छन्ति। पुनश्च फलानि अपि परार्थाय, अन्यस्य कृते फलानि अपि यच्छन्ति। अतः वृक्षाः सत्पुरुषाः इति वक्तुं शक्नुमः। अनन्तरं तृतीयं श्लोकम्। अहो येषां वरं जन्म सर्वप्राण्युपजीवनं, धन्या महिरुहा येभ्यो निराशां यान्ति नार्थिनः। अर्थिनः निराशां न प्राप्नुवन्ति, न यान्ति। कुतः? कारणं येषां जन्म एव वरं श्रेष्ठं। किमर्थं श्रेष्ठः जन्म? कारणं वृक्षाः सर्वेषां प्राणिनाम् उपजीविकायाः साधनं, सर्वप्राण्युपजीवनम्। अतः धन्या महिरुहा, महिरुहा इत्युक्ते वृक्षाः धन्याः, येभ्यो निराशां न प्राप्नुवन्ति अर्थिनः इति। सङ्कल्पः। वृक्षेण या समस्याः उक्ताः ताः सम्यक् रूपेण निवारयामः आदौ। नाम तद् सर्वम् अपसारयामः। ततः पुनश्च तस्य समस्यायाः सम्यक् समाधानं कर्तुं प्रयासं कुर्मः। पुनश्च सर्वदा मनसः शान्त्यर्थं बहिः गन्तव्यम् इत्यपेक्षया अपि कक्षायां किञ्चित् तूष्णीम् उपविशामश्चेत् सम्यक् भवति। तदानीं मनसः चाञ्चल्यं न भवति। तदपि तत्र अनुभूतं। नाम शान्तवातावरणे सम्यक् विषयाः स्मर्यन्ते, ततः
वयं कक्षायां शान्तवातावरणं रचयामः। वृक्षः यथा फल पुष्प पत्र काष्ठमाध्यमेन सर्वान् तोषयति परोपकारञ्च करोति तथा वयमपि परोपकारविषये अवश्यं चिन्तयामः। किन्तु परोपकारविषये चिन्तयामः तत्तु सत्यं, तद् आदौ वृक्षस्य हानिं न जनयामः तदपि अलं भवति। परोपकारः कुर्मः न कुर्मः वा तदपेक्षया वृक्षस्य हानिं न कुर्मः एव इति सङ्कल्पः। यावच्छक्यं वृक्षच्छेदनस्य प्रतिवादः कर्तव्यः एव। कदाचित् परिस्थित्यनुगुणं कर्तुं न शक्यते, नाम सर्वकारीयजनाः कुर्वन्ति चेत् तदानीं प्रतिवादः क्रियते चेत् कदाचित् क्लेशः उत्पद्येत। ततः यत्र यत्र प्रतिवादः कर्तुं शक्यते तत्र प्रतिवादस्तु अवश्यं कुर्मः। पुनश्च वृक्षारोपणम् अवश्यं कर्तव्यं। वृक्षच्छेदनस्य प्रतिवादः कदाचित् परिस्थिति अनुगुणं न शक्यते, परन्तु वृक्षारोपणं सुतरां शक्यते। वयं प्रतिदिनं वा भवतु, प्रतिमासं प्रतिसप्ताहं वा भवतु, वृक्षारोपणकार्यक्रमस्य आचरणं वयम् अवश्यं कुर्मः इति। विद्यालयेपि वयं, यतोहि वयं छात्राध्यापकाः, वयं भाविकाले गत्वा शिक्षकाः भवामः, शिक्षकरूपेण पाठयामः, अध्यापकवृत्तिम् आचरामः। ततः वयं विद्यालये अपि अस्मिन् विषये छात्राणां कृते बोधयामः। न केवलं बोधयामः, अपि तु स्वयं कृत्वा प्रदर्शयामश्चेत् छात्राः अनुकुर्वन्ति। अन्ये शिक्षकाः पश्यन्ति चेत् ते अपि कदाचित् अनुकुर्वन्ति। ततः वयम् आदौ विद्यालयं यदा वयं गच्छामः, उद्योगार्थं गच्छामः, तत्र शिक्षकपदम् अलङ्कुर्मः, तदानीं वयं तत्रापि मासे वा सप्ताहे वा प्रतिदिनं वा एवं वृक्षारोपणकार्यक्रमः, पुनश्च परिवेशस्वच्छताकार्यक्रमः इत्यादि कार्यक्रमाः वयं कुर्मः आदौ। अनन्तरं परिवेशस्वच्छताविषये ध्यानम् अवश्यं दद्मः। पुनश्च प्लास्टिक् अद्यतनयुगे वर्तमानकाले एका महती समस्या अस्ति, प्लास्टिक् इति। वयं यदा आपणं गच्छामः तदानीं किमपि स्वीकृत्य न गच्छामः, तत्र गत्वा प्लास्टिक् बेग् यच्छन्तु इति वदामः। तद् अस्माकं कृते एव हानिं जनयति। वयं प्लास्टिक् इत्यस्य उपयोगः न्यूनतया कुर्मः। कदाचित् न कुर्मश्चेत् बहु सम्यक् भवति, परन्तु सुतरां, नाम किमित्युक्तौ सुतराम् एवं न शक्यते, नाम सहसा एव प्लास्टिक् इत्यस्य उपयोगः न कुर्मः इति उक्त्वा उपयोगः न कुर्मः इति न भवति। किञ्चित् किञ्चित् वा न्यूनतया उपयोगं कृत्वा अनन्तरं तद् अग्रिमकाले तद् भवति एवं, नाम सम्पूर्णतया उपयोगः न कुर्मः इति। पुनश्च उपयोगे सति अपि कदाचित्, नाम परिस्थिति अनुगुणं कदाचित् उपयोगं कुर्मश्चेत् प्लास्टिक् इत्यस्य तदपि सम्यक्तया स्थापयामः। कुत्रापि मार्गे न क्षिपामः, डस्ट्बिन् मध्ये स्थापयामः, पुनर्नवीकरणार्थं प्रेषयामः। तत् प्रेषयामश्चेदपि अलं भवति। नो चेत् परिवेशस्वच्छताकाले तद् सर्वं स्वीकृत्य एकत्र संस्थाप्य तत् प्रेषयामः, तदपि अलं भवति, परन्तु कुत्रापि न क्षिपामः। यथाशक्यं न्यूनतया उपयोगः कर्तव्यः प्लास्टिक् इत्यस्य। इदानीं पश्यन्तु, अत्र चित्रमाध्यमेन वयं द्रष्टुं शक्नुमः। किमित्युक्तौ अत्र पश्यन्तु, आदिमं नाम चित्रं किमस्ति, वृक्षः किं कृतवान्, फलं सर्वं तस्य पृष्ठे एव स्थापितवान्। एषः यः गतवान् मनुष्यः, सः कर्तनयन्त्रं नीत्वा गतवान्। भवान् कर्तयति चेत् सः फलं न यच्छति इति। भवान् कर्तनयन्त्रं क्षिपति चेत्, वृक्षेण सह मित्रसम्बन्धं स्थापयति चेत् तदानीं सः फलं यच्छति इति। एवमेव भवति, अस्माभिर्सह अपि एवमेव भवति। वयं छेदनं कुर्मश्चेत् अस्माकमेव हानि। न वयं ततः छायां प्राप्नुमः, अपि च फलमपि न प्राप्नुमः। तदानीम् अस्माकमपि क्लेशः। पुनश्च
द्वितीयं चित्रं पश्यतु। तत् छेदनकार्यं कर्तुं कश्चन आगतवान् अस्ति। लघुबालकः गत्वा तद् प्रतिवादं कृत्वा तद् छेदनकार्ये बाधां जनयन्ति लघुबालाः। एवमेव अस्माभिरपि कर्तव्यं। वयं तु प्रौढाः। अपि च तृतीयं चित्रमपि पश्यतु। यत्र यत्र वृक्षच्छेदनं कृतं तत्र तत्र यथा मनुष्याणाम् आघातः भवति चेत् प्राप्यते चेत् तदानीं यथा वयं तद् स्टिचिङ्ग् कार्यम् इत्यादिकं कारयामः तथा एव लघुबालकः कृत्वा पुनश्च भोजयति सः। एवम् अस्माभिरपि कर्तव्यं। वृक्षस्य कृते अस्माकं मैत्रीभावः अपेक्षितः। अनन्तरं पश्यन्तु, लघुलघुवृक्षाणां रोपणकार्यम् अस्माभिरवश्यं कर्तव्यमस्ति। पुनश्च एवं प्लास्टिक् इत्यादीनां प्रतिदिनं मा भवतु। प्रतिदिनं समयः न प्राप्यते चेत् प्रतिसप्ताहे कर्तुं शक्यते। प्रतिमासे अवश्यं कर्तव्यमेव। रविवासरे वा तद् विरामदिवसेषु एवं परिवेशे सर्वत्र अटित्वा यत्र कुत्रापि प्लास्टिक् इत्यादि संस्थापितम् अस्ति चेत् तत् सर्वं सङ्गृह्य एकत्र एकीकृत्य तत् सर्वं पुनर्नवीकरणार्थं प्रेषणीयं, यथा परिवेशस्य हानिः न स्यात् इति। विद्यालये अपि गत्वा विद्यालयछात्राणां कृते एवं वक्तव्यं। नाम सप्ताहे एकस्मिन् दिवसे वा मासे एकस्मिन् दिवसे वा वृक्षारोपणकार्यक्रमः कर्तव्यः। तदर्थं तेषां कृते प्रोत्साहनं दातव्यं भवति। स्वयमपि कृत्वा प्रदर्शयेत् कदाचित्, तदानीं छात्राः अपि अनुकुर्वन्ति। एवं भित्तिषु अपि मोटो स्थापयितुं शक्यते। लेट्स् प्लांट ट्रीस्, लेट्स् प्लांट होप्स्। वयं वृक्षारोपणं कुर्मश्चेत् अस्माकमेव नाम आशापूरणं भवति इति। पुनश्च अत्र पश्यन्तु, एवं वयं बहुधा पश्यामः। वयम् आपणेषु गच्छामश्चेत् किं भवति, नाम एकं वा द्वयं वा किमपि स्वीकुर्मश्चेदपि तद् बिल् पेपर् यच्छन्ति आपणिकाः। तत् सर्वथा स्वीकर्तव्यम् इति तु नास्ति। बिल् आवश्यकं भवति, परन्तु इलेक्ट्रानिक् रूपेण अपि दातुं शक्नोति खलु। ई बिल्, इलेक्ट्रानिक् बिल् मोबैल् मध्ये मोबैल् नम्बर् द्वारा आगच्छन्ति चेत् अलं भवति। किमर्थं तद् पत्रस्य कागदस्य वृथा उपयोगः कर्तव्यः। पुनश्च वयं विद्यालये बहुधा पश्यामः, लघुबालाः न जानन्ति ते किं कुर्वन्ति, किञ्चिदेव लिखित्वा तत् पत्रं कर्गजं वा विदीर्णं कृत्वा क्षिपति। ते न जानन्ति। तेषां कृते बोधनीयं यत् पत्रस्य निर्माणवेलायां वृक्षच्छेदनं क्रियते, ततः सम्यक् उपयोगः कर्तव्यः। वयं जानीमः, संस्कृतभारत्याः कार्यकर्तारः किं कुर्वन्ति, नाम वयं यत् एकस्मिन् पार्श्वे किमपि लिखामः तत् पत्रं स्वीकृत्य ते अपरस्मिन् पार्श्वे तदुपरि लिखन्ति। नाम तेषां मध्ये तथा अस्ति, अस्माकं मध्ये तथा भाव्यं। नाम पत्रस्य उपयोगः वृथा न कर्तव्यः। पुनश्च पत्रं विदीर्णं कृत्वा किञ्चित् लिखित्वा तद् अशुद्धं जातं चेत् सम्पूर्णं विदीर्णं कृत्वा क्षिपति छात्राः। तेषां कृते बोधनीयम्, एवं क्षेपणकार्यं मास्तु। तत्र यत् अशुद्धमस्ति तत् कर्तयित्वा तद् अधोभागे लेखयितुं शक्यते इति। पुनश्च एवं इंटर्नेट् माध्यमेन बिल् इत्यादिकं यत्किमपि इंटर्नेट् द्वारा शक्यते चेत् तद् इंटर्नेट् द्वारा स्वीकर्तुं शक्यते। वृथा कर्गजस्य उपयोगः न कर्तव्यः। पुनश्च एवम् अस्ति, पाम् आयिल् अस्ति, सोप् अस्ति, लाण्ड्री डिटर्जेण्ट् अस्ति, शेम्पू अस्ति। एतत् सर्वं नाम संसाधनद्रव्याणाम् उपयोगः न्यूनीकर्तव्यः, कदाचित् न कर्तव्यः। तद् परिवेशस्य हानिं जनयन्ति एतानि वस्तूनि। पुनश्च अत्र यत् रिन्यू कर्तुं शक्यते, रिन्यूवेबल् यत् अस्ति, नाम यत् उपयोगं कुर्मश्चेत् तत् पुनः मृत्तिकया सह मिश्रणं भवति तस्य। नाम तथा प्लास्टिक् इत्यादि उपयोगः मास्तु। तत्स्थाने एतादृश पदार्थानाम् उपयोगः सर्वथा कर्तुं शक्यते इति। पुनश्च एवं
लोकेषु एवं प्रचारः अपि कर्तव्यः। हिंदी मध्ये अस्ति, पेड़ पौधे मत करो नष्ट, सांस लेने में होगा कष्ट। नाम वयम् एवं वदामः, यदि वयं वृक्षाणां छेदनं कुर्मः, तेषां कृते हानिं जनयामः, तर्हि अस्माकं कृते भविष्यकाले श्वासोच्छ्वासप्रक्रियायां कष्टम् अनुभूयते इति। अनन्तरं वृक्षों की जब करोगे रक्षा तभी बनेगा जीवन अच्छा। यदा वयं वृक्षाणां रक्षणं कुर्मः तदा अस्माकं जीवनं सुकरं भविष्यति इति। इदानीं वयम् अनुभवात्मकशिक्षणं प्राप्तवन्तः, तत्र गत्वा अनुभूतवन्तः, सङ्कल्पं च स्वीकृतवन्तः। इदानीम् अनुभवात्मकं शिक्षणं नाम किम् इत्युक्तौ आङ्ग्लभाषायां वदामः एक्स्पीरियन्शियल् लर्निङ्ग्। एक्स्पीरियन्शियल् लर्निङ्ग् is a learning method that involves gaining knowledge and skills through direct experience and reflection. It is also known as learning by doing or learning through action. अनुभवात्मकं शिक्षणम्। अनुभवात्मकं शिक्षणम् एका शिक्षणपद्धतिरस्ति यत्र प्रत्यक्षानुभवेन चिन्तनेन च ज्ञानं कौशलं च प्राप्तुं शक्यते। कृत्वा शिक्षणम् इत्यपि वक्तुं शक्यते। प्रकृतौ अनुभवात्मकं शिक्षणं। प्रकृतौ अनुभवात्मकं शिक्षणं नाम यत्र प्रकृत्या सह प्रत्यक्षसम्पर्कः भवति, एवं च तेन या शिक्षणप्रक्रिया जायते तत्र सहजाधिगमेन सह प्रत्यक्षानुभवमपि प्राप्तुं शक्यते। लाभाः। अस्मिन् नाम अनुभवात्मकप्रशिक्षणे वा छात्राः क्षेत्रसमीक्षादि नाम फील्ड सर्वे इत्यादि क्रियाकलापेषु प्रवृत्ताः भवन्ति। अस्मिन् छात्राः स्वानुभवविषये चिन्तयन्ति। अत्र किञ्चित् टङ्कणदोषः अस्ति। छात्राः इति विसर्गः भवति, पुनश्च स्वानुभवविषये चिन्तयन्ति इति, चिन्तयति नास्ति, चिन्तयन्ति भवन्ति। ते कक्षाशिक्षणेन सह वास्तविकपरिस्थितिषु कथं वर्तितव्यं तद् ज्ञानं प्राप्नुवन्ति। एतेन कौशलं व्यवहारश्च विकासं प्राप्नोति। अर्जितज्ञानस्य व्यावहारिक उपयोगविषये शिक्षयति। पुनश्च छात्राणां समीक्षात्मकविश्लेषणं संश्लेषणकौशलं च विकसितुं साहाय्यं करोति। सांस्कृतिकजागरूकतायाः विकासे साहाय्यं करोति। कथं भवति एक्स्पीरियन्शियल् लर्निङ्ग्? अत्र मुख्यरूपेण भवन्तः द्रष्टुं शक्नुवन्ति। एकं तु डू अस्ति, नाम करणीयः, अनन्तरमस्ति रिफ्लेक्ट्, प्रभावः कुत्र भवति, अनन्तरम् अप्लै, प्रयोगः। डू इत्यस्मिन् स्थाने आदौ किमस्ति? एक्स्पीरियन्स्। पार्टिसिपेण्ट्स् एन्गेज् इन् लर्निङ्ग् एक्टिविटी, नाम अनुभवः। एक्स्पीरियन्स् इत्युक्ते अनुभवः। शिक्षण लर्निङ्ग् एक्टिविटी इत्युक्ते शिक्षणक्रियाकलापः, गतिविधयः। तत्र छात्राः शिक्षणक्रियाकलापेषु आत्मानं व्यापारयन्ति, नाम क्रियाकलापं कुर्वन्ति इति। अनन्तरं शेर्, नाम तद् पार्टिसिपेण्ट्स् रिव्यू वाट् occurred ड्यूरिङ्ग् द एक्टिविटी, नाम क्रियमाणक्रियाकलापसमये किं घटितं, किं जातं, तस्मिन् विषये छात्राः समीक्षां कुर्वन्ति। अनन्तरं प्रोसेस्, प्रक्रिया, रिव्यू हौ द एक्टिविटी वाज परफॉर्म्ड, कथं क्रियाकलापाः कृताः तस्मिन् विषये चिन्तनम्। अनन्तरं जनरलाइज, सामान्यीकरणं, क्रियाकलापाः एवं च जीवनकौशलानि, अनयोः अन्तःसम्पर्कः अस्ति न वा इति विषये चिन्तनम्। अनन्तरमस्ति अप्लै, प्रयोगः, रिलेट न्यू स्किल्स टू एव्रिडे लाइफ, नाम दैनन्दिनजीवने नवीनकौशलस्य अनुप्रयोगः इति। अत्र पश्यन्तु, एकः छात्रः प्रतिभाशाली अस्ति। अयं प्रतिदिनं
एकघण्टाम् अपराह्णे एकघण्टां यावत् तत्रैव नाम एवम् अरण्यस्थाने गत्वा वृक्षेण सह एवं सम्पर्कं संस्थाप्य तत्रैव एकघण्टां यावत् यापयति। ततः अस्य मानसिकशारीरिकस्थितिः बहु उत्तमा अस्ति इति मम मित्रमस्ति एषः। अनन्तरम् एतत् प्रकृतौ अनुभवात्मकं शिक्षणम् उक्तं खलु मया। तत् प्रकृतौ अनुभवात्मकं शिक्षणम् अस्माकं वङ्गप्रदेशीयः न तु वङ्गप्रदेशी अस्माकं भारतस्य गर्वभूताः इमे रवीन्द्रनाथ टेगर् महाभागाः। भवन्तः जानन्ति एव एतेषां क्रियाकलापाः। एते एव प्रथमतया अस्माकं एतेषां शान्तिनिकेतनम् अस्ति विश्वभारतीविश्वविद्यालयः तत्र एव इदानीमपि प्रायः अस्ति इति भावयामि। एतेषां काले एते तत्रैव प्रकृतौ अनुभवात्मकशिक्षणविषये बहु उक्तवन्तः आसन्। एतेषां मते कक्षाप्रकोष्ठे चतुर्षु भित्तिषु आबद्धं कृत्वा वयं शिक्षां प्रदास्यामश्चेत् तत् यथा छात्रान् उपकरोति तदपेक्षया वयं प्रकृतौ मुक्तवातावरणे छात्राणां कृते शिक्षां यच्छामश्चेत् तद् बहु उपकरोति। एते तस्मिन् समये शान्तिनिकेतनम् इत्यस्मिन् स्थाने विश्वभारतीविश्वविद्यालयः इदानीं तत्र वर्तते। तत्र एते प्रतिदिनं प्रकृतौ शिक्षणं यच्छन्ति स्म। भवन्तः पश्यन्तु तत्रैव प्रकृतिः एव ते एव उपविष्टाः। पुनश्च छात्राः प्रौढाः अपि आगत्य पठन्तः वर्तन्ते, पाठयन्ति अध्यापकः। एवं रूपेण तदानीमारभ्य प्रकृतौ शिक्षणस्य माहात्म्यम् आसीत्, अद्यापि अस्ति इति। यदत्र सौष्ठवं किञ्चित् तद् गुरोः मे नहि, यदत्र असौष्ठवं किञ्चित् तद् ममैव न गुरोः इति उक्त्वा विरमामि विस्तरात्। धन्यवादः।